शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमप्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरः शूरवरप्रदः महागणपतिर्बुद्धिप्रियक्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनाशनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अविघ्नस्तुम्बुरु सिंहवाहनो मोहिनीप्रियः कटकण्ठो राजपुत्रः शाकलः संवितोमितः कूष्माण्डः सामसम्भूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मवित्प्रियः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यगः कराहतिध्वस्तसिन्धुसलिलपूषदन्तभित् उमाङ्ककेलिकुतुकी मुक्तिदः कुलपावनः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यहतदैत्यश्रीपादाहतिजितक्षितिः सद्यो जातस्वर्णमुञ्जं मेखली दुर्निमित्तहृत् दुःस्वप्नहृत्प्रसहनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरखण्डरदखण्डवैशाखसंस्थितः चित्राङ्गश्यामदशनो भालचन्द्रो हविर्भुजः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गजपतिर्ध्वजी देवदेवस्मरप्राणदीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नमहाचलः वराहरदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिभवो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपहा शम्भुहास्यभूः शम्भुतेजा शिवाशोकहारि गौरी सुखावहः उमाङ्गमलजो गौरी तेजो भूस्वर्धुनी भवः यज्ञकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुप्श्रुतिः ब्रह्माण्डकुम्भचिद्व्योम भालसत्यशिरोरुहः जगज्जन्मलयोन्मेष निमेषोऽग्न्यर्कसोमदृक् गिरीन्द्रैकरदो धर्मा धर्मोष्ठः सामबृंहितः ग्रहर्क्षदशनो वाणी जिह्वो वासवनासिकः भ्रूमध्यसंस्थितकरो ब्रह्मविद्यामदोदकः कुलाचलांसः सोमार्कघण्टो रुद्रशिरोधरः नदीनदभुजः सर्पाङ्गुलीकस्तारकानखः व्योमनाभिः श्रीहृदयो मेरुपृष्ठोर्णवोदरः कुक्षिस्थयक्षगन्धर्वरक्षकिन्नरमानुषः पृथ्वीकटिः सृष्टिलिङ्गः शैलोरुर्दसृजानुकः पातालजङ्घो मुनिपात्कालाङ्गुष्ठस्त्रयीतनुः ज्योतिर्मण्डललाङ्गूलो हृदयालाननिश्चलः हृत्पद्मकर्णिकाशाली वियत्केली सरोवरः सद्भक्तध्याननिगडपूजावारी निवारितः प्रतापी काश्यपो मन्ता गणको विष्टपी बली यशस्वी धार्मिको जेता प्रथमप्रमथेश्वरः चिन्तामणिर्द्वीपपति कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः तीव्राशिरोद्धृतपदो ज्वालिनी मौलिलालितः नन्दानन्दितपीठश्रीर्भोगदो भूषितासनः सकामदायिनी पीठस्फुरद्दुग्रासनाश्रयः तेजोवती शिरोरत्नं सत्या नित्यावतंसितः। सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजालयः। लिपिपद्मासनाधारो वह्निधामत्रयालयः। उन्नतप्रपदो गूढगुल्फः संवृतपार्ष्णिकः। पीनजङ्घश्लिष्टजानु स्थूलो रूप्रोन्नमत्कटिः। निम्ननाभिस्थूलकुक्षिः बृहद्भुजः। पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः। भग्नवामरदस्तुङ्गः सव्यदन्तो महाहनुः। ह्रस्वनेत्रत्रयः शूर्पः कर्णो निबिडमस्तकः। स्तबकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः। सर्पहारकटिसूत्रः सर्पयज्ञोपवीतवान्। सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः। सर्पकक्षोदराबन्धः सर्पराजोत्तरच्छदः। रक्तो रक्ताम्बरधरो रक्तमालाविभूषणः। रक्तेक्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः। श्वेतः श्वेताम्बरधरः श्वेतमालाविभूषणः। श्वेतातपत्ररुचिरः श्वेतचामरवीजितः। सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः। सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः। सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणम्। सर्वदेववरः शार्ङ्गी बीजपूरी गदाधरः। शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः। किरीटी कुण्डलीहारी वनमाली शुभाङ्गदः। इक्षुच्चापधरः शूली चक्रपाणी सरोजभृत्। पाशी धृतोत्पलः शाली मञ्जरीभृत् स्वदन्तभृत्। कल्पवल्लीधरो विश्वाभयदैककरो वशी। अक्षमालाधरो ज्ञानमुद्रावान्मुद्गरायुधः। पूर्णपात्री कम्बुधरो विधृताङ्कुशमूलकः। करस्थाम्रफलश्च्यूतकलिकाभृत्कुठारवान्। पुष्करस्थः स्वर्णघटी पूर्णरत्नाभिवर्षकः। भारती सुन्दरीनाथो विनायकरतिप्रियः। महालक्ष्मीप्रियतमः सिद्धलक्ष्मी मनोरमः। रमा रमेश पूर्वाङ्गो दक्षिणो मा महेश्वरः। महीवराह वामाङ्गो रतिकन्दर्पपश्चिमः। आमोदमोदजननः सम्प्रमोदप्रमोदनः। संवर्धितमहावृद्धिरुद्धिसिद्धिप्रवर्धनः। दन्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः। मदनावत्याश्रीताङ्घ्रीकृतवैमुख्यदुर्मुखः। विघ्नसम्पल्लवः पद्मः सर्वोन्नतमदद्रवः। विघ्नकृन्निम्नचरणो द्राविणी शक्तिसत्कृतः। तीव्रा प्रसन्ननयनो ज्वालिनी पालितैकदृक्। मोहिनी मोहनो भोगदायिनी कान्तिमण्डनः। कामिनी कान्तवक्त्रश्रीरधिष्ठितवसुन्धरः। वसुधारामदोन्नादो महाशङ्खनिधिप्रियः। नमद्वसुमतीमाली महापद्मनिधिप्रभुः। सर्वसद्गुरुसंसेव्य शोचिष्केशहृदाश्रयः। ईशानमूर्धा देवेन्द्रशिखः पवननन्दनः। प्रत्युग्रनयनो दिव्यो दिव्यास्त्रशतपर्वधृक्। ऐरावतादिसर्वाशावारणो वारणप्रियः। वज्राद्यस्त्रपरिवारो गणचण्डसमाश्रयः। जया जयपरिकरो विजया विजयावहः। अजयार्चितपादाब्जो नित्यानन्दवनस्थितः। विलासिनीकृतोल्लासः शौण्डी सौन्दर्यमण्डितः। अनन्तानन्तसुखदः सुमङ्गलसुमङ्गलः। ज्ञानाश्रयक्रियाधार इच्छाशक्तिनिषेवितः। सुभगा संश्रितपदो ललिता ललिताशयः। कामिनी पालनः कामकामिनी केलिलालितः। सरस्वत्याश्रयो गौरीनन्दनः श्रीनिकेतनः। गुरुगुप्तपदो वाचा सिद्धो वागीश्वरीपतिः। नलिनी कामुको वामा रामो ज्येष्ठा मनोरमः। रौद्री मुद्रितपादाब्जो हुम्बिजस्तुङ्गशक्तिकः। विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः। अमृताब्धिकृतावासो मदघूर्णितलोचनः। उच्छिष्टोच्छिष्टगणको गणेशो गणनायकः। सार्वकालिकसंसिद्धिर्नित्यसेव्यो दिगम्बरः। अनपायोऽनन्तदृष्टिरप्रमेयो जरामरः। अनाविलो प्रतिहतिरच्युतोऽमृतमक्षरः। अप्रतर्क्योऽक्षयो जय्यो नाधारो नामयो मलः। अमेयसिद्धिरद्वैतमघोरो अग्निसमाननः। अनाकारोऽब्धिभूम्यग्निबलघ्नो व्यक्तलक्षणः। आधारपीठमाधार आधाराधेयवर्जितः। आखुकेतन आशापूरक आखुमहारथः। इक्षुसागरमध्यस्थ इक्षुभक्षणलालसः। इक्षुचापातिरेकश्रीरिक्षुचापनिषेवितः। इन्द्रगोपसमानश्रीरिन्द्रनीलसमद्युतिः। इन्दीवरदलश्याम इन्दुमण्डलमण्डितः। इद्मप्रिय इडाभाग इडावानिन्दिराप्रियः। इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः। ईशानमौलिरीशान ईशानप्रिय ईतिहा। ईषणात्रयकल्पान्त ईहा मात्रविवर्जितः। उपेन्द्र उडुभृन्मौलिरुडनाथकरप्रियः। उन्नतानन उत्तुङ्ग उदारस्त्रिदशाग्रणीः। ऊर्जस्वानूष्मलमद ऊहापोह दुरासदः। ऋग्यजुस्सामनयन रुद्धिसिद्धिः समर्पकः। ऋजुचित्तैकसुलभो ऋणत्रयविमोचनः। लुप्तविघ्नस्वभक्तानां लुप्तशक्तिः सुरद्विषां। लुप्तश्रीर्विमुखार्चानां लूता विस्फोटनाशनः। एकारपीठमध्यस्थ एकपादकृतासनः। एजिताखिलदैत्यश्रीरेधिताखिलसंश्रयः। ऐश्वर्यनिधि ऐश्वर्यमैहिकामुष्मिकप्रदः। ऐरं मदसमोन्मेष ऐरावतसमाननः। ओङ्कारवाच्य ओङ्कार ओजस्वानोषधीपतिः। औदार्यनिधिरौद्धत्यधैर्य औनन्त्यनिःसमः। अङ्कुशः सुरनागानाम् अङ्कुशाकारसंस्थितः। अह समस्तविसर्गान्तपदेषु परिकीर्तितः। कमण्डलुधरः कल्पकपर्दिकलभाननः। कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः। कदम्बगोलकाकारः कूष्माण्डगणनायकः। कारुण्यदेह कपिलः कथकः कटिसूत्रभृत्। खर्वः खड्गप्रियः खड्गः खान्तान्तस्थखनिर्मलः। खल्वाटशृङ्गनिलय खट्वाङ्गी खदुरासदः। गुणाढ्यो गहनो गद्यो गद्यपद्यसुधार्णवः। गद्यगानप्रियो गर्जो गीतगीर्वाणपूर्वजः। गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः। गुहाशयो गुडाब्धिस्थो गुरुगम्यो गुरुर्गुरुः। घण्टाघर्घरिकामाली घटकुम्भो घटोदरः। अङ्कारवाच्योऽङ्कारो अङ्काराकारशुण्डभृत्। चण्डश्चण्डेश्वरश्चण्डी चण्डेशश्चण्डविक्रमः। चराचरपिता चिन्तामणिश्चर्वणलालसः। छन्दश्छन्दोद्भवश्छन्दो दुर्लक्ष्यश्छन्दविग्रहः। जगद्यो निर्जगत्साक्षी जगदीशो जगन्मयः। जप्यो जपपरो जाप्यो जिह्वा सिंहासनप्रभुः। झलज्झलोल्लसद्दान झङ्कारी भ्रमराकुलः। टङ्कारस्फारसंरावष्टङ्कारमणिनूपुरः। ठद्वयी पल्लवान्तस्थः सर्वमन्त्रेषु सिद्धिदः। डिण्डिमुण्डो डाकिनीशो डामरो डिण्डिमप्रियः। ढक्कानिनादमुदितो ढौङ्को ढुण्ढिविनायकः। तत्त्वानां प्रकृतिस्तत्त्वं तत्त्वं पदनिरूपितः। तारकान्तरसंस्थानस्तारकस्तारकान्तकः। स्थाणुस्थाणुप्रियस्थाता स्थावरं जङ्गमं जगत्। दक्षयज्ञप्रमथनो दाता दानं दमोदया। दयावान् दिव्यविभवो दण्डभृद्दण्डनायकः। दन्तप्रभिन्ना भ्रमालो दैत्यवारणदारणः। दंश्रालग्नद्वीपघटो देवार्थनृगजाकृतिः। धनं धनपतेर्बन्धुर्धनदो धरणीधरः। ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः। ध्वनिप्रकृतिचीत्कारो ब्रह्माण्डावलिमेखलः। नन्द्यो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः। निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः। परं व्योम परं धाम परमात्मा परं पदम्। परात्परः पशुपतिः पशुपाशविमोचनः। पूर्णानन्दपरानन्दः पुराणपुरुषोत्तमः। पद्मप्रसन्नवदनः प्रणताज्ञाननाशनः। प्रमाणप्रत्ययातीतः प्रणतार्तिनिवारणः। फणिहस्तः फणिपतिः फूत्कारः फणितप्रियः। बाणार्चिताङ्घ्रियुगलो बालकेली कुतूहली। ब्रह्म ब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः। बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः। बृहन्नादाग्र्यचीत्कारो ब्रह्माण्डावलिमेखलः। भ्रूक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः। भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः। भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः। मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तो मनोमयः। मेखलाहीश्वरो मन्दगतिर्मन्दनिभेक्षणः। महाबलो महावीर्यो महाप्राणो महामनाः। यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः। यशस्करो योगगम्यो याज्ञिको याजकप्रियः। रसो रसप्रियो रस्यो रञ्जको रावणार्चितः। राज्यरक्षाकरो रत्नगर्भो राज्यसुखप्रदः। लक्षो लक्षपतिर्लक्ष्यो लयस्थो लड्डुकप्रियः। लासप्रियो लास्यपरो लाभकृल्लोकविश्रुतः। वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः। विकर्ता विश्वतश्चक्षुर्विधाता विश्वतोमुखः। वामदेवो विश्वनेता वज्रिवज्रनिवारणः। विवस्वद्बन्धनो विश्वाधारो विश्वेश्वरो विभुः। शब्दब्रह्मः शमप्राप्य शम्भुशक्तिगणेश्वरः। शास्ता शिखाग्रनिलयः शरण्यशम्बरेश्वरः। षड्ऋतुः कुसुमस्रग्वी षडाधारः षडक्षरः। संसारवैद्यः सर्वज्ञः सर्वभेषजभेषजं। सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदकः। सिन्दूरितमहाकुम्भः सदसद्भक्तिदायकः। साक्षी समुद्रमथनः स्वयं वेद्यः स्वदक्षिणः। स्वतन्त्रः सत्यसङ्कल्पः सामगानरतः सुखी। हंसो हस्तिपिशाचीशो हवनं हव्यकव्यभुक्। हव्यं हुतप्रियो हृष्टो हृल्लेखा मन्त्रमध्यगः। क्षेत्राधिपक्षमा भर्ता क्षमा क्षमपरायणः। क्षिप्रक्षेमकरक्षेमानन्दक्षोणिः सुरद्रुमः। धर्मप्रदोऽर्थदः कामदाता सौभाग्यवर्धनः। विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः। अभिरूप्यकरो वीरश्रीपदो विजयप्रदः। सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः। मेधादकीर्तिदः शोकहारि दौर्भाग्यनाशनः। प्रतिवादिमुखस्तम्भो रुष्टचित्तप्रसादनः। पराभिचारशमनो दुःखः बन्धमोक्षदः। लवस्त्रुटिकलाकाष्ठा निमेषस्तत्परक्षणः। घटीमुहूर्तप्रहरो दिवा नक्तमहर्निशम्। पक्षो मासर्त्वयनाब्दयुगं कल्पो महालयः। राशिस्तारातिथिर्योगो वारः करणमंशकम्। लग्नं होरा कालचक्रं मेरु सप्तर्षयो ध्रुवः। राहुर्मन्दः कविर्जीवो बुधो भौमः शशी रविः। कालसृष्टिस्थितिर्विश्वं स्थावरं जङ्गमं जगत्। भूरापोऽग्निर्मरुद्व्योमाहङ्कृतिः प्रकृतिः पुमान्। ब्रह्मा विष्णु शिवो रुद्र ईशशक्तिः सदाशिवः। त्रिदशा पितरः सिद्धा यक्षा रक्षांसि किन्नराः। सिद्धविद्याधरा भूता मनुष्या पशवः खगाः। समुद्रा सरितः शैला भूतं भव्यं भवोद्भवः। साङ्ख्यं पातञ्जलं योगं पुराणानि श्रुतिस्मृतिः। वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः। आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकम्। वैखानसं भागवतं मानुषं पाञ्चरात्रकं। शैवं पाशुपतं कालामुखं भैरवशासनं। शाक्तं वैनायकं सौरं जैनमार्हतसंहिता। सदसद्व्यक्तमव्यक्तं सचेतनमचेतनम्। बन्धो मोक्षः सुखं भोगो योगः सत्यमणुर्महान्। स्वस्ति हुं फट् स्वधा स्वाहा शौषड्वौषड्वषण्णमः। ज्ञानं विज्ञानमानन्दो बोधसंवित्समोसमः। एक एकाक्षराधार एकाक्षरपरायणः। एकाग्रधीरेकवीर एकोनेकस्वरूपधृक्। द्विरूपो द्विभुजो द्व्यक्षो द्विरदो द्वीपरक्षकः। द्वैमातुरो द्विवदनो द्वन्द्वहीनो द्वयातिगः। त्रिधामा त्रिकरस्त्रेता त्रिवर्गफलदायकः। त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिः शस्त्रिलोचनः। चतुर्विधवचो वृत्तिपरिवृत्तिप्रवर्तकः। चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्भुजः। चतुर्विधोपायमयश्चतुर्वर्णाश्रमाश्रयः। चतुर्थी पूजनप्रीतश्चतुर्थी तिथिसम्भवः। पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्य पञ्चकृत्तमः। पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः। पञ्चतालः पञ्चकरः पञ्चप्रणवमातृकः। पञ्चब्रह्ममयस्फूर्ति पञ्चावरणवारितः। पञ्चभक्षप्रियः पञ्चबाणपञ्चशिखात्मकः। षट्कोणपीठ षट्चक्रधामा षट्ग्रन्थिभेदकः। षडङ्गध्वान्तविध्वंसी षडङ्गुलमहाहृदः। षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः। षड्वैरीवर्गविध्वंसी षडूर्मीभयभञ्जनः। षट्तर्कदूर षट्कर्मा षड्गुणः षड्रसाश्रयः। सप्तपातालचरणः सप्तद्वीपोरुमण्डलः। सप्तस्वर्लोकमुकुटः सप्तसप्तिवरप्रदः। सप्ताङ्गराज्यसुखदः सप्तर्षिगणवन्दितः। सप्तछन्दोनिधिः सप्तहोत्र सप्तस्वराश्रयः। सप्ताधिकेलिकासारः सप्तमातृनिषेवितः। सप्तछन्दो मोदमदः सप्तछन्दो मखप्रभुः। अष्टमूर्तिर्ध्येयमूर्तिरष्टप्रकृतिकारणम्। अष्टाङ्गयोगफलभ्रूदष्टपत्राम्बुजासनः। अष्टशक्तिसमानश्रीरष्टैश्वर्यप्रवर्धनः। अष्टपीठोपपीठश्रीरष्टमातृसमावृतः। अष्टभैरवसेव्योऽष्टवसुवन्ध्योऽष्टमूर्तिभृत्। अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविः प्रियः। अष्टश्रीरष्टसामश्रीरष्टैश्वर्यप्रदायकः। नवनागासनाध्यासी नवनिध्यनुशासितः। नवद्वारपुरावृत्तो नवद्वारनिकेतनः। नवनाथ महानाथो नवनागविभूषितः। नवनारायणस्तुल्यो नवदुर्गानिषेवितः। नवरत्नविचित्राङ्गो नवशक्तिशिरोधृतः। दशात्मको दशभुजो दशदिक्पतिवन्दितः। दशाध्यायो दशप्राणो दशेन्द्रियनियामकः। दशाक्षरमहामन्त्रो दशाशाव्यापि विग्रहः। एकादशमहारुद्रैस्तुतश्चैकादशाक्षरः। द्वादशद्विदशाष्टादि दोर्दण्डास्त्रनिकेतनः। त्रयोदशभिदा भिन्नो विश्वे देवाधिदैवतम्। चतुर्दशेन्द्रवरदश्चतुर्दशमनुप्रभुः। चतुर्दशाद्यविद्याढ्यश्चतुर्दशजगत्पतिः। साम पञ्चदश पञ्चदशी शीतांशु निर्मलः। तिथि पञ्चदशाकारस्तिथ्या पञ्चदशार्चितः। षोडशाधारनिलयः षोडशस्वरमातृकः। षोडशान्तपदावासः षोडशेन्दुकलात्मकः। कला सप्तदशी सप्तदश सप्तदशाक्षरः। अष्टादशद्वीपपतिरष्टादशपुराणकृत्। अष्टादशौषधिसृष्टिरष्टादशविधिस्मृतः। अष्टादशलिपिव्यष्टि समष्टिज्ञानकोविदः। अष्टादशान्नसम्पत्तिरष्टादशविजातिकृत्। एकविंशः पुमानेकविंशत्यङ्गुलिपल्लवः। चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः। सप्तविंशतितारेशः सप्तविंशतियोगकृत्। द्वात्रिंशद्भैरवाधीशश्चतुस्त्रिंशन्महाहृदः। षट्त्रिंशत्तत्त्वसम्भूतिरष्टत्रिंशत्कलात्मकः। पञ्चाशद्विष्णुशक्तीशः पञ्चाशन्मातृकालयः। द्विपञ्चाशद्वपुश्रेणी त्रिषष्ट्यक्षरसंश्रयः। पञ्चाशदक्षरश्रेणी पञ्चाशद्रुद्रविग्रहः। चतुष्षष्टि महासिद्धियोगिनी वृन्दवन्दितः। नमदेकोनपञ्चाशन्मरुद्वर्गनिरर्गलः। चतुष्षष्ट्यर्थनिर्णेता चतुष्षष्टिकलानिधिः। अष्टषष्टिमहातीर्थक्षेत्रभैरववन्दितः। चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः। शतानन्दः शतपत्रायतेक्षणः। शतानीकः शतमखः शतधारावरायुधः। सहस्रपत्रनिलयः सहस्रफणिभूषणः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सहस्रनाम संस्तुत्यः सहस्राक्षबलापहः। दशसाहस्रफणिभृत्फणिराजकृतासनः। अष्टाशीतिसहस्राद्य महर्षिस्तोत्रपाठितः। लक्षाधारप्रियाधारो लक्षाधारमनोमयः। चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशकः। चतुरशीतिलक्षाणां जीवानां देहसंस्थितः। कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशु निर्मलः। शिवोद्भवाद्यष्टकोटिवैनायकधुरन्धरः। सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः। त्रयस्त्रिंशत्कोटिसुरश्रेणी प्रणतपादुकः। अनन्तदेवतासेव्यो ह्यनन्तशुभदायकः। अनन्तनामानन्तश्रीरनन्तोऽनन्तसौख्यदः। अनन्तशक्तिसहितो ह्यनन्तमुनिसंस्तुतः।